सामानाधिकरण्यं कथं भवति यदि उपन्यस्तम् तदुपरि अपि तत्त्वं पदयोः सामानाधिकरण्यं च नामरूप व्याकरणश्रुत्य अवगतं भवति इत्यपि अत्र प्रतिपाद्यते। अत्र अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इति वाक्येन किं ज्ञायते इति चेत् ब्रह्मात्मकतयैव जीवस्य शरीरिणः स्वनाम भाक्त्वात्। अतः अत्र शरीरी परमात्मा, जीवः स्वशरीरं प्रति यद्यपि शरीरी परन्तु परमात्मानं प्रति शरीरमेव भवति। अतः तत्र स्वनामभाक्त्वं कथं भवति इति चेत् ब्रह्मात्मकतयैव भवति इत्युच्यते। अतः तत्त्वम् इति सामानाधिकरण्यप्रवृत्तयोः द्वयोरपि पदयोः ब्रह्मैव वाच्यम्। एवञ्च ये ये शब्दाः लोके सन्ति वेदेऽपि वा सन्ति ते सर्वेपि ब्रह्मवाचका एव भवन्ति। अत्रापि तत् त्वम् इति उच्यते चेत् सामानाधिकरण्यं च अत्र तत्त्वं पदयोः ब्रह्मैव वाच्यं भवति इति तत एव सामानाधिकरण्यं नेयम्। तर्हि तत्पदस्य कोऽर्थः त्वं पदस्य कोऽर्थः इति पृच्छ्यते चेत् तत्र उच्यते तत्र तत्पदं जगत्कारणभूतं सकल कल्याण गुण गणाकरं निरवध्यं निर्विकारम् आचष्टे इति। यांशेषः न्यायप्रसिद्धौ आचार्यैः कार्यकारणभावाद्वा शरीरात्मभावाद्वा एवं उपचाराद्वा एवं रीत्या बहुधा वर्णितम्। अत्र राजा राष्ट्रम् इत्युच्यते। राजा राष्ट्रम् इति उच्यते चेत् किं केवलं राजा मात्रं राष्ट्रं वा? नास्ति खलु। राज्यमन्यत् राजा अन्यः, तदापि तत्र सामानाधिकरण्यं दृश्यते। एवम् आदित्यो यूपः इति उच्यते। आदित्यो यूपः इत्यत्रापि सामानाधिकरण्यं दृश्यते। तत्र तु गौणकल्पः। एवं तत्तस्थलानुगुणं सामानाधिकरण्यं बहुधा नेयं भवति इत्युच्यते सिद्धान्ते। एवञ्च अत्र शरीरात्मभावः कार्यकारणभावः एतत् सम्बन्धद्वयेन अत्र सामानाधिकरण्यं भवति। कथमिति चेत् कारणत्वं किं निबन्धनं? शरीरात्मभावनिबन्धनमेव। यतः पूर्वम् उक्तं सूक्ष्मजगत् विशिष्टं ब्रह्म कारणं स्थूलजगत् विशिष्टं ब्रह्म कार्यम् इत्युक्तं। तत्र वैशिष्ट्यं च विशेषणविशेष्यभावेन शरीरात्मभावेन च भवति इत्युक्तम्। अतः तत्सर्वं दृश्यमाने दृष्टं सति जगत्कारणभूतं सकलकल्याण गुणगणाकरं निरवध्यं निर्विकारम् आचष्टे। एतेन यद्यपि जगत्कारणं ब्रह्म भवति तदापि कार्यत्वप्रयुक्तदोषाः नैव प्रसज्यन्ते ब्रह्मणि इत्युच्यते। निरवध्यं किमति? निरवध्यं निर्विकारम् इत्युक्तम्। अतः आचष्टे। त्वमिति च त्वं शब्देन किमुच्यते इति चेत् तदेव ब्रह्म जीवान्तर्यामिरूपेण सशरीरप्रकार विशिष्टम् आचष्टे इति। अतः जीवान्तर्यामित्वं त्वं शब्देन बोध्यते। तेन सशरीर प्रकार विशिष्टं शरीर विशिष्टं ब्रह्म इत्युच्यते। पूर्वं दिव्यात्मस्वरूपं जगत्कारणत्वेन अवस्थितं ब्रह्म तत्शब्देन प्रतिपादितं। त्वं शब्देन तु जीवशरीरी, अतः जीववैशिष्ट्यं च ज्ञायते। जीववैशिष्ट्यं च तत्तज्जीवविशिष्टवेषेण इति वक्तव्यम्। एवञ्च मदन्तर्यामी अन्यः
तदन्तर्यामी अन्यः त्वदन्तर्यामी अन्यः इत्येव लोके व्यवहारः। अतः तत्तद्वेषेण सर्वं तावत् भिन्नं भिन्नं भवति स्वरूपम्। अत एव पश्यन्तु आकाशादिकरणे आकाशस्य आकाश आकाशाद्येव खलु इमानि सर्वाणि भूतानि जायन्ते इत्येवम् अस्ति। अत्र श्रुतप्रकाशिकायाम् एवम् अभिहितम् आकाशशरीरी ब्रह्म कारणम् इत्युक्तम्। भावप्रकाशिकायां तु एवं नास्ति। कुत इति चेत् आकाशशरीरिणः ब्रह्मणः प्रकृतिशरीरब्रह्मण प्रकृतेः कारणत्वं नास्ति खलु। आकाशशरीरी ब्रह्म प्रकृतेः कारणं न इति उच्यते। एवञ्च नैव भवति खलु, यतः तत्तद्विशिष्टवेषेण दृश्यमाने सति अत्र नैव घटते तत्। अतः अयमपि उपायः अस्ति, समाधानमस्ति इति वक्तुम् एवं श्रुतप्रकाशिकायाम् अभिहितम् इत्यनुगृहीतं भावप्रकाशिकायाम्। एवञ्च तत्तद् जीव विशिष्टः परमात्मा इति उच्यते चेत् सर्वत्र भिन्न भिन्न एव आत्मा इत्येव स्वीकार्यम्। यतः तत्तद् विशेषणभेदेन विशेष्यभेदस्यापि अवर्जनीयत्वात् इत्युच्यते। अतः त्वमिति च तदेव ब्रह्म जीवान्तर्यामि रूपेण सशरीर प्रकार विशिष्टम् आचष्टे इति। तदेवं प्रवृत्तिनिमित्तभेदेन प्रवृत्तिनिमित्तम् अत्र भिन्नं भवति खलु। कुत इति चेत् तच्छब्देन ब्रह्मस्वरूपमात्रम् उच्यते, कारणत्वम् इत्यादिकं मात्रं। त्वं शब्देन तु जीवान्तर्यामी ब्रह्म उच्यते अत्र। अतः द्वयोरपि पदयोः प्रवृत्तिनिमित्तं भिन्नं भवति। अतः प्रवृत्तिनिमित्तभेदेन एकस्मिन् ब्रह्मण्येव तत् त्वम् इति द्वयोः पदयोः वृत्तिः उक्ता, बोधकत्वम् उक्तम्। अतः ब्रह्मबोधकत्वमेव द्वयोरपि पदयोः अस्ति, परन्तु तत्र प्रवृत्तिनिमित्तं तु भिन्नं भवति इति कृत्वा नैव एकार्थत्वं पर्यायत्वं वा। तेषां पक्षे तु पर्यायत्वं स्यात्, एवम् एकार्थत्वं स्यात्। अस्माकं पक्षे एकार्थत्वमपि नास्ति, पर्यायत्वमपि नास्ति, अतः दोषः नास्ति इति। अनन्तरम् अन्योपि विषयः उच्यते, दोषः अनन्तरमेव आगच्छति। एवञ्च ब्रह्मणः निरवध्यत्वं निर्विकारत्वं सकलकल्याण गुणगणाकरत्वं जगत्कारणत्वं च अबाधितम्। एतत् सर्वम् अबाधितं भवति अस्माकं सिद्धान्ते, कारणत्वमपि अबाधितं भवति इत्युच्यते। यतः शरीरात्मभावस्यैव सत्त्वात् तेनैव सर्वनिर्वाहात् तदपि श्रुत्यनुगुणमेव अस्माभिः निर्वाह्यते। अतः अत्र कोऽपि दोषः नास्ति, अतः सर्वम् अबाधितं भवति, नदि बाधः अस्मत्सिद्धान्ते नास्ति इति अनेन प्रतीकेन अभिहितं भवति। पुनः अत्र अयं विषयः, तर्हि लोके एवं नास्ति खलु। सर्वे घटः इति उच्यते चेत् घटमेव गृह्णन्ति, न तु घटविशिष्टं परमात्मानम्। एवं लोके कथं? लोके व्यवहारः अन्यः, भवता तु अन्यथा व्यवहारः क्रियते, तत् कथं भवति इति चेत् तत्र समाधिः आचार्यैः उच्यते। अश्रुतवेदान्ताः पुरुषाः सर्वे पदार्थाः सर्वे जीवात्मानश्च ब्रह्मात्मका इति न पश्यन्ति। दर्शनमेव सर्वेषाम्। अत्र भगवद्गीतायाम् एवम् उपदिष्टम्, चतुर्विधाः भक्ताः सन्ति भगवतः, एवं दुष्कृतिनः अपि चतुर्विधाः सन्ति। तत्र दुष्कृतिष्वपि केचन सन्ति, ते ज्ञानिनः, ज्ञानमस्ति, रावणवत् ज्ञानमस्ति, भगवत्तत्त्वविषयकज्ञानं तेषामस्ति एव, तथापि ते ब्रह्मणि परमात्मनि असूयया तद् नैव अङ्गीकुर्वन्ति, द्वेषमेव प्रदर्शयन्ति इत्युक्तम्। एवं रीत्या
अत्र लोके कथं भवति नाम अज्ञानमेव पूरितं भवति सर्वेषाम् अतः तमसा आवृताः सर्वेपि किं पश्यन्ति नाम सर्वे ब्रह्मात्मकाः इति नैव पश्यन्ति तत्तत् वस्तुत्वेन रूपेणैव पश्यन्ति इतोपि गत्वा ते किं कुर्वन्ति इति चेत् शरीरात्मभावः नास्ति शरीरमेव आत्मत्वेन गृह्णन्ति एवं रीत्या देहात्मभ्रमोऽपि भवति स्वतन्त्रात्मभ्रमोऽपि भवति अतः एतत् सर्वं किम् अश्रुतवेदान्तिनाम् एवमेव भवति इत्युच्यते अश्रुतवेदान्ताः पुरुषाः सर्वे पदार्थाः सर्वे जीवात्मानश्च ब्रह्मात्मका इति न पश्यन्ति सर्वशब्दानाञ्च केवलेषु तत्तत् पदार्थेषु वाच्यैकदेशेषु वाच्य पर्यवसानं मन्यन्ते इति नाम अपर्यवसानवृत्तिः पर्यवसानवृत्तिः इति द्वेधा उच्यते अत्र पर्यवसानवृत्तिः नाम एतादृशम् एकदेशे पर्याप्तं भवति अत्र मन्नारुडिस्वामिवर्यैः एवं साम्प्रदायिकरीत्या उपदिष्टमिति श्रुतं मया किमिति नाम अपर्यवसानवृत्तिः नाम अहम् इति उच्यते चेत् अपर्यवसानवृत्तिः पर्यवसानवृत्तिः नाम अडियेन् दासः इति यतः दासः इति उच्यते चेत् तदानीं परमात्मपर्यन्तं न गच्छति दासत्वं परमात्मनो नास्ति खलु अतः दासः इति उच्यते चेत् अत्र पर्यवसानवृत्तिः भवति अपर्यवसानवृत्तिः अहम् इति उच्यते चेत् अहं ब्रह्मास्मि इत्यर्थः भवति मत्शरीरी परमात्मा इत्ययमर्थः साम्प्रदायिकरीत्या अयं विषयः साधुः भवति शास्त्ररीत्या नैव भवति यतः अस्मत्सम्प्रदाये एव दासभावः अङ्गीक्रियते इतरेषां पक्षे नास्ति खलु अतः साम्प्रदायिकरीत्या अयं पक्षः समीचीनः भवति एतद् वयं वैष्णवाः इति कृत्वा अत्र दासेन विज्ञापितं तावदेव अतः अत्र अहम् एवं दासः द्वयोः पदयोः भेदः अस्ति खलु इत्युक्तं तैः अत्र एवं वाच्यैकदेशेषु वाच्यपर्यवसानं मन्यन्ते एकदेशे एव पर्यवसानं मन्यन्ते अतः ते अश्रुतवेदान्ताः भवन्ति तैः नैव ज्ञायते अयं शब्दः परमात्मवाची यत्किमपि वदामश्चेत् परमात्मपर्यन्तमेव व्यवहर्तव्यम् इति नैव ज्ञायते तैः अतः ते एवं मन्यन्ते वाच्यपर्यवसानं मन्यन्ते इदानीं वेदान्तवाक्यश्रवणेन ब्रह्मकार्यतया तदन्तर्यामितया च सर्वस्य ब्रह्मात्मकत्वम् इत्युक्तम् अत्र तदर्थमेव न्यायप्रसिद्धौ यदुक्तं तद् विज्ञापितं कार्यकारणभावाद्वा शरीरात्मभावाद्वा भवति समानाधिकरण्यम् इति अत्र द्वयमपि आचार्यैः निर्दिष्टं ब्रह्मकार्यतया तदन्तर्यामितया च इत्युक्तम् अतः अन्तर्यामित्वमपि अस्ति ब्रह्मकार्यत्वमपि अस्ति वस्तुनः एवं कारणत्वम् अन्तर्यामित्वं च भगवतः अस्ति एतादृश व्यवहारादेव सर्वेपि शब्दाः ब्रह्मवाचकाः इति सिद्ध्यति अतः तदन्तर्यामितया च सर्वस्य ब्रह्मात्मकत्वं सर्वशब्दानां तत्तत् प्रकारसंस्थित ब्रह्मवाचित्वं च जानन्ति तत्तत् प्रकार संस्थित ब्रह्मवाचित्वं पूर्वमुक्तं घटः इति उच्यते चेत् नीलो घटः इत्युक्तं नैल्यं घटत्वं घटत्वविशिष्ट द्रव्यं तद् अभिमानि देवता तदन्तर्यामि परमात्मा एवम् एकः सङ्घातः तत्र गृह्यते सङ्घातरूपेणैव गृह्यते
न तु अत्र सामान्यतः घटमात्रं नैव गृह्यते, नैव अत्र केवलं गुणमात्रं न गृह्यते इत्युक्तम्। अत एव अस्माकम् अनन्तरमेव आगमिष्यति निर्विकल्पकं सविकल्पकम् इति प्रत्यक्षस्वरूपं विशोध्यते आचार्यैः। तदानीं निर्विकल्पकप्रत्यक्षं नाम एकजातीयद्रव्येषु प्रथमपिण्डग्रहणं निर्विकल्पकम् इत्युक्तम्। द्वितीयादिपिण्डग्रहणं सविकल्पकम् इति उच्यते आचार्यैः। कुतः इति चेत् केनचित् विशेषणेन युक्तमेव सर्वं वस्तु गृह्यते, विशेषणरहितं किमपि न गृह्यते। अतः इदम् इत्थम् इत्येव गृह्यते सर्वैरपि। अतः वस्तुना ग्रहणं तावत् विशेषरहितं नैव भवति इति अस्माकं प्रत्यक्षसिद्धान्तः उच्यते। तदर्थं च अत्र केवल गुणमात्रग्राहित्वं वा द्रव्यमात्रग्राहित्वं वा न भवति, परन्तु कतिपयगुणानां स्वरूपस्य च ग्रहणं वा अग्रहणं वा स्यात्, परन्तु सर्वात्मना नास्ति इति न वक्तुं शक्यते। अत्र आनन्दमयाधिकरण भाष्ये अरुणाधिकरण विषयः प्रस्तुतः भगवता भाष्यकृतः। तत्र बहूनि वाक्यानि उपात्तानि नाम लौकिकवाक्यानि। किमिति नाम वायव्यं श्वेतमालभेत इत्युच्यते, एवं शुक्लः पटः इत्युच्यते, पटस्य शुक्लो भागः इत्युच्यते, एवं रक्तं रूपं पश्य इत्युच्यते। अत्र पश्यन्तु, वायव्यं श्वेतम् आलभेत इत्युच्यते वेदवाक्यम्, श्वेतम् आलभेत इत्युच्यते। तर्हि श्वेतशब्देन किमुच्यते? श्वैतिमा उच्यते। श्वैत्यरूपगुणमात्रग्रहणमेव तत्र। तर्हि गुणः गृहीतश्चेत् गुणस्य आलम्बनं कथं भवति? विशेषणं तत् कथं भवति गुणस्य? तत्र कथं श्वेतशब्दस्य कथं ग्रहणम् इति चेत् मीमांसकैरेव एवम् अभिहितम्। किमिति नाम अत्र उपात्तद्रव्यकस्थलं तत् वायव्यम् इत्युक्तं, वायुदेवताकं श्वेतम् इत्युक्तं। तर्हि केवलगुणस्य वायुदेवताकत्वं न सिद्ध्यति। अतः मीमांसकाः किं वदन्ति? अत्र उपात्तद्रव्यकस्थलत्वात् अतः तत्र वायव्यम् इत्यनेन द्रव्यम् उक्तम्, अतः श्वेतशब्देनापि द्रव्यमेव उक्तं भवति। अतः श्वेतम् अजम् आलभेत, वायुदेवताकं श्वेतम् अजम् आलभेत इति वाक्यार्थः इति तत्र सिद्धान्तितः। अनन्तरं शुक्लः पटः इत्युच्यते। शुक्लः पटः इति उच्यते चेत् अत्र पटः इति द्रव्यम् उक्तं, शुक्लः इति गुणवाची, तयोः कथं समानाधिकरण्यम् इति चेत् पटपदस्य तत्र सत्त्वात् तस्मिन् पटे एव शौक्ल्यम् अन्वेति इति कृत्वा शुक्लशब्देनापि अत्र शुक्लविशिष्टपटः अङ्गीक्रियते, शुक्लविशिष्टं द्रव्यमेव तत्र उच्यते इत्येव अङ्गीक्रियते इति सिद्धान्तः अभिहितः। मीमांसकैरपि एवमेव अङ्गीकार्यम्, नैयायिकैरपि एवमेव अङ्गीकार्यम्। अतः विशिष्टे एव वस्तुनि इति। परन्तु पश्यन्तु, पटस्य शुक्लो भागः इति उच्यते। पटस्य शुक्लो भागः इति उच्यते चेत् तत्र पटस्य इति षष्ठीविभक्तिः, शुक्लो भागः इति प्रथमा विभक्तिः, तत्र समानाधिकरण्यं न भवति। परन्तु शुक्लशब्दस्य कुत्र अर्थः, कस्मिन् विषये अर्थः इति चेत् गुणे एव। यतः पटस्य शुक्लो भागः, एकः चित्रपटः अस्ति, चित्रपटे शौक्ल्यं मात्रं पृथक् दृश्यते अस्माभिः, तत्र शौक्ल्यं मात्रं दृश्यते चेत् पटस्य शुक्लो भागः इत्युच्यते। तादृशस्थलेषु एवं व्यवहारः भवति। परन्तु रक्तं रूपं पश्य इति कश्चन वदति, रक्तं रूपं पश्य इति उच्यते चेत्
तत्र रक्तशब्देन केवलं रूपमेव उच्यते, रक्तं रूपं पश्य इति। अतः अत्र रूपशब्देन गुणमात्रस्य ग्रहणम्। एवञ्च रक्तिमा रूपं तदेव तत्र द्रव्यं नास्ति। एवञ्च यत्र द्रव्योपात्तस्थलं द्रव्यम् उपात्तं भवति वाक्ये तत्र एवं भवति। द्रव्यम् अनुपात्तं चेत् तत्र कथं भवति व्यवहारः इति ज्ञातव्यम्। अतः तत्र उच्यते सर्वत्रापि सर्वशब्दानां तत्तत् प्रकार संस्थित ब्रह्मवाचित्वं च जानन्ति, श्रुतवेदान्ताः एवं जानन्ति, तदर्थम् एवम् उक्तम्। पुनः लौकिक व्युत्पत्ति ननु एवं गवादिशब्दानां तत्तत् पदार्थवाचितया व्युत्पत्तिः बाधिता स्यात्। लोके कथं भवति? प्रत्यक्षतः वयं किं पश्यामः? घटं पश्यामश्चेत् अयं घटः, इयं गौः, अयं गौः इत्येव व्यवहरामः। अतः गोत्रविशिष्टे एव वस्तुनि शक्तिः गृह्यते। परन्तु भवता सर्वेपि शब्दाः ब्रह्मवाचकाः इति उच्यते भवता। एवम् उच्यते चेत् लौकिकव्युत्पत्तिः बाधिता स्यात्। तत्पृच्छते नन् एवं गवादिशब्दानां तत्तत् पदार्थवाचितया व्युत्पत्तिः बाधिता स्यात्। नैवं सर्वे शब्दाः अचित् जीव विशिष्टस्य परमात्मनो वाचका इत्युक्तम्। अस्माभिः किमुक्तम्? गवादिशब्दानां गोत्वप्रतिपादने शक्तिर्नास्ति इत्युक्तं वा? गोत्वादिप्रतिपादने शक्तिर्नास्ति इति नोक्तम् अस्माभिः। परन्तु तत्तज्जातिविशिष्ट गुणविशिष्ट अचेतनविशिष्ट चेतनविशिष्ट परमात्मवाचित्वम् अङ्गीकृतम् अस्माभिः। यतः तद् लौकिकव्युत्पत्त्या इति न, वैदिकव्युत्पत्त्या वेदः एवमेव बोधयति। अतः तदर्थम् अस्माभिः अङ्गीकृतम्। अतः अचित् जीवविशिष्टस्य परमात्मनः वाचका इत्युक्तम्। नामरूपे व्याकरवाणी इत्यत्र, नामरूपे व्याकरवाणी इत्यत्र अचिद्विशिष्ट जीवविशिष्ट परमात्मवाचित्वं सर्वेषां शब्दानाम् इत्युक्तम्। तत्र लौकिकाः पुरुषाः शब्दं व्याहरन्तः शब्दवाच्ये प्रधानांशस्य परमात्मनः प्रत्यक्षादि अपरिच्छेद्यत्वात् वाच्यैकदेशभूते वाच्यसमाप्तिं मन्यन्ते। लौकिकाः पुरुषाः किं कुर्वन्ति नाम ते वेदान्तं न जानन्ति, वेदान्तज्ञानं तेषां नास्ति। अतः यः शब्दः उक्तः तस्य परमात्मवाचित्वं न ज्ञातं। प्रधानांशः परमात्मवाचित्वमेव इति नैव ज्ञातं तेन लौकिकपुरुषेण। अतः सः किं करोति? एकदेशे एव वाच्यत्वम् अङ्गीकृत्य व्यवहरति। तदुच्यते अत्र। तत्र लौकिकाः पुरुषाः शब्दं व्याहरन्तः शब्दवाच्ये प्रधानांशस्य परमात्मनः प्रत्यक्षादि अपरिच्छेद्यत्वात्। पूर्वम् उक्तम् एकः विषयः पूर्वम् उक्तः, किमिति नाम जीवोऽपि प्रत्यक्षविषयो नास्ति, जीवः नित्यः इत्युच्यते। परन्तु अयं मृतः अयं जातः इति उच्यते। अयं मृतः अयं जातः इति लोके व्यवह्रियते खलु। तत्र कथम् इति चेत् देहवियोगात् मृतः इति, देहयोगात् जातः इति, एवमेव लोके व्यवहारः। कुतः एवं भवति? जीवः नित्यः खलु इति चेत् प्रत्यक्षविषयत्वं जीवस्य नास्ति इत्युच्यते। अतः देहविशिष्टवेषेणैव ग्रहणं लोके अस्ति, न तु साक्षात्। एतत् अनुमानेन वा आन्तरप्रत्यक्षेण वा अथवा शास्त्रजन्य योगजन्यप्रत्यक्षेण वा भवति, तत् तावदेव अङ्गीक्रियते। अतः जीवस्यैव एवं भवति चेत् परमात्मनः कथं भवति? प्रत्यक्षादि अपरिच्छेद्यत्वात् वाच्यैकदेशभूते
वाच्यसमाप्तिं मन्यन्ते वाच्यं समाप्तं भवति वाच्यैकदेशे एव वाच्यं समाप्तं भवति इति ते मन्यन्ते वेदान्तश्रवणेन च व्युत्पत्तिः पूर्यते तदानीमेव व्युत्पत्तिः पूर्यते तत्पूर्वं नास्ति पूर्तिः नास्ति एवमेव वैदिकाः सर्वे शब्दाः पर्यन्तान् स्वार्थान् बोधयन्ति वैदिकाः सर्वे शब्दाः पर्यन्तान् स्वार्थान् बोधयन्ति अयं विषयः स्वीकार्यः यतः पूर्वमीमांसायां प्रथमाध्याये तृतीयपादे लोकवेदाधिकरणम् इति एकमधिकरणमस्ति य एव लौकिकाः त एव वैदिकाः इति तत्र सिद्धान्तः कृतः अतः शब्देषु लौकिक वैदिक भेदः नास्ति लौकिक-वैदिक भेदः नास्ति केचित्तु पारिभाषिक शब्दाः स्युः आदि यूपः इत्युच्यते यूपः इति उच्यते चेत् तत्र पारिभाषिकवचनं तत् अतः तत्र नास्ति सत्यं परन्तु सामान्यतः अत्र ये एव लौकिकाः ते एव वैदिकाः इत्येव नियमः अतः वैदिकाः सर्वे शब्दाः परमात्मपर्यन्तान् स्वार्थान् बोधयन्ति स्वार्थ परमात्मपर्यन्तानेव स्वार्थान् बोधयन्ति इत्येव तत्र अर्थः गृह्यते अतश्च किं भवति इति चेत् लोके प्रयुज्यमानाः शब्दाः एवं अर्थाश्च सर्वे वैदिकशब्देभ्यः एव आगताः इत्येव अत्र निरूप्यते आचार्यैः वैदिका एव सर्वे शब्दाः वेदात् उद्धृत्य परेणैव ब्रह्मणा सर्वपदार्थान् पूर्ववत् सृष्ट्वा तेषु परमात्मपर्यन्तेषु पूर्ववन्नामतया प्रयुक्ताः तदाह मनुः इति वैदिका एव सर्वे शब्दाः ते शब्दाः वेदात् उद्धृत्य इन्द्रः इति उच्यते इन्द्रः इति उच्यते चेत् वेदे इन्द्रः इत्यस्ति अयम् इन्द्रः इति शब्दः वेदात् उद्धृत्य लोके सृष्टः परमात्मना तदन्तर्यामितया भगवान् गच्छति एवञ्च परमात्मवाचित्वं तस्य भवति शब्दस्य इत्युच्यते अतः परेणैव ब्रह्मणा सर्वपदार्थान् पूर्ववत् सृष्ट्वा पूर्ववत् सृजति इत्युच्यते तेषु परमात्मपर्यन्तेषु पूर्ववत् नामतया प्रयुक्ताः नामतया नाम नाम अयम् इन्द्रः अयम् देवः अयम् मनुष्यः अयम् तिर्यक् अयम् नृत्य उच्यते तदाह मनुः इति सर्वेषां तु स नामानि कर्माणि च पृथक् पृथक् वेदशब्देभ्य एवादौ पृथक् संस्थाश्च निर्ममे अत्र सर्वेषां तु स नामानि सर्वेषां पदार्थानां नामानि तेषां कर्माणि च पृथक् पृथक् साङ्कर्यं नैव भवति अयमेव भगवतः सर्वज्ञत्वं निरूपयति साङ्कर्यं नैव भवति तत्तत् पुण्यपापकर्मानुगुणं तत्तत् कर्म तत्तद् रूपं तत्तन्नाम एवं रीत्या भवति अतः पृथक् पृथक् वेदशब्देभ्यः एव आदौ सृष्टिदशायां पृथक् संस्थाश्च संस्थाः संस्थानानि रूपाणि शरीराणि यावत् निर्ममे निर्माणम् अकरोत् इत्यर्थः इति संस्थाः संस्थानानि रूपाणि इति यावत् आह च भगवान् पराशरः श्रीमती वैष्णवे पुराणे एवमनुगृहीतं नाम रूपं च भूतानां कृत्यानां च प्रपञ्चनं वेदशब्देभ्य एवादौ देवादीनां चकारसः मनुस्मृतौ एवं विष्णुपुराणे च
एकरूपेणैव निरूपणं भवति। अतः सर्वासामपि स्मृतीनाम् एकरूपत्वमेव। एतदेव स्मृत्यनवगाहदोषप्रसङ्गे इति चेत् न अन्यस्मृत्यनवगाहदोषप्रसङ्गात् इत्युक्तम्। अतः सर्वासामपि स्मृतीनां वैदिकस्मृतीनाम् एकरूपत्वमेव। अतः अत्र देवादीनां चकारसः इति स्वयं च आह भगवान् पराशरः इति श्रुतिश्च सूर्याचन्द्रमसौ धाता यथा पूर्वम् अकल्पयत् इति। यथा पूर्वम् अकल्पयत् इति सूर्यादीन् पूर्ववत् परिकल्प्य नामानि च पूर्ववत् चकार इत्यर्थः। पूर्ववत् चकार इति तत्र देवतादिगणे शब्द इति चेत् नातः प्रभवात् प्रत्यक्षानुमानाभ्याम् अत एव च नित्यत्वं समाननामरूपत्वाच्च आवृत्तावप्यविरोधो दर्शनात् स्मृतेश्च इति त्रिभिः सूत्रैः अत्र वेदस्य अपौरुषेयत्वं वेदस्य च नित्यत्वं वेदशब्देभ्यः एव सर्वेषामपि पदार्थानां सृज्यत्वम् इत्यादिकं सर्वम् अत्र भगवता सूत्रकृता स्पष्टं व्याहृतम्। एवञ्च सर्वं तावत् सुसम्पन्नं भवति अस्मत् सिद्धान्ते न तु इतरेषां सिद्धान्ते। एवञ्च अत्र वेदशब्देभ्यः एव खलु सर्वं क्रियते भगवता। अतः नैव विरोधः भवति इत्युच्यते। अतः सूर्यादीन् पूर्ववत् परिकल्प्य नामानि च पूर्ववत् चकार इत्यर्थः। एवं जगद्ब्रह्मणोः अनन्यत्वं प्रपञ्चितम्। तदनन्यत्वम् आरम्भणशब्दादिभ्यः इत्यत्र अनन्यत्वं वाचारम्भणं विकारो नाम ध्येयं मृत्तिकेत्येव सत्यम् इति वाक्यमेव प्रथमम् उपात्तम् भाष्यकृता। तेन जगद्ब्रह्मणोः अनन्यत्वं तत्र प्रपञ्चितम्। अत्रापि इदमेव वाक्यं प्रथमम् उदाहृतम्। अतः तेन एकेन ज्ञानेन सर्वस्य ज्ञातता उपपादिता भवति। अनन्यत्वम् अत्र उक्तम्। श्रुतप्रकाशयाकृतः पश्यन्ति अनन्यत्वमेव खलु सूत्रकारेण उक्तम्, न तु एकत्वं न वा ऐक्यम् उक्तम्। अनन्यत्वम् इत्येव उक्तम्। अनन्यत्व प्रतिपादनेनैव अस्माकं सिद्धान्ते एव अभिरुचिः भगवतः सूत्रकृतः इति। अस्मत् गुरुचरणैः ताताचार्यैः एकः विषयः अभिहितः। सामान्यतया वयं वदामः आकाशस्थल्लिङ्गात् एवम् आनन्दमयो अभ्यासात् एतादृशेषु सूत्रेषु श्रुतौ आनन्दमयशब्दः श्रुतः। एवम् आकाशविषयेऽपि आकाशः इति श्रुतः, ज्योतिः इति श्रुतम्। यत् पदं श्रुतं तदेव सूत्रेऽपि योजितं भगवता सूत्रकृता। परन्तु सर्वत्र प्रसिद्धोपदेशात् इत्यत्र कुतः सर्वं कल्विदं ब्रह्म इत्येव खलु अस्ति। सर्वम् इति कुतः न योजितं, सर्वत्र इति कुतः योजितं। सर्वम् इत्येव खलु योजयितुं शक्यते। यदा इतरेषु सर्वेष्वपि अनन्तरम् अत्ता एवम् अन्तः एवमेव खलु अस्ति, वैश्वानरः एवमेव खलु अस्ति, एवमेव अस्तु नाम किमर्थं सर्वत्र इत्युक्तं। सर्वम् इति नोक्तं सूत्रकृता। किमर्थम् एवम् उक्तम् इति ताताचार्यैः मणिगणे पृष्टं। मया न ज्ञातम्। तदेन मया न ज्ञातम् इति विज्ञापितं। तदानीं गुरुचरणाः एवम् उक्तवन्तः, किमपि न सूत्रकृतः अभिप्रायं पश्यतु, अद्वैतपक्षे तेषाम् आदरः नास्ति। यदि सर्वं प्रसिद्धोपदेशात् इति उच्यते चेत् स्वरूपतादात्म्यं स्यात्। सर्वत्र इति उच्यते चेत् सर्वत्र भगवान् वसति इति अन्तर्यामित्वमेव उक्तं स्यात्। अन्तर्यामित्वमेव उक्तं स्यात् इति कृत्वा सर्वत्र इत्युक्तम्।
ह्यः उक्तं खलु वासनात् वासुदेवस्य वासिदन्ते जगत्त्रयं सर्वबोधिनिवासोऽसि इति। एवं सर्वत्र इति सप्तम्यन्तप्रयोगः कृतः। तेन सर्वान्तर्यामित्वमेव सूत्रकृतः अभिप्रायः। अद्भुतरूपं समाधानम् आचार्यैः उक्तं। तेषां श्रीभाष्यवर्षिणी इति एक श्रीभाष्यव्याख्या अनुगृहीता। तत्र अयं विषयः अस्ति इति मन्ये। तत्र अनुगृहीतम् आचार्यैः। अतः अत्र सर्वम् इति नोक्तं, सर्वत्र इत्येव सूत्रकारेण सूत्रितम्। अतः अनन्यत्वम् उक्तमत्र। अनन्यत्वमेव न तु ऐक्यम् इति। अनन्यत्वं तावत् लोके वयं वदामः, भवान् किम् असलान् वा असलान् वा इति पृच्छामः। वस्तुतः सः अन्य एव, तथापि लोके व्यवहारः एवम् अस्ति। अत्रैव उपचारः इत्युच्यते। परन्तु भगवान् तावत् सर्वहितैषी खलु। अतः स एव अस्माकम् अत्यन्तप्रियतमः अनन्यः। अतः अनन्यत्वमेव भवति इति कोत्तिमङ्गलं स्वामिवर्यैः अभिधम्। एवञ्च तेन एकेन ज्ञातेन सर्वस्य ज्ञातता उपपादिता भवति। एवं सर्वस्य ब्रह्मकार्यत्वप्रतिपादनेन तदात्मकतैव सत्यत्वं न अन्यथा। सत्यत्वं नाम अस्ति शब्दवाच्यत्वम् इत्यर्थः। तदुच्यते खलु, सन्तमेनं ततो विदरुति अस्ति ब्रह्मेति चेत् वेद इत्युच्यते। तत्र कथं वाक्यार्थः? ब्रह्म अस्ति इति न, ब्रह्म नास्ति इति वेद चेत् सः असत्। ब्रह्म अस्ति इति वेद चेत् सः सत् इत्युच्यते। एवम् अतः तस्य सत्त्वं नाम सत्यत्वं। सत्यत्वम् आत्मसत्ता कदा भवति? भगवतः ज्ञाने सति अयं सत्यः इत्युच्यते। नाम भगवान् मदन्तर्यामी, तस्य शरीरम् अहम् इत्याकारकज्ञानम् आगतं चेदेव मम अत्र सत्ता भवति, मम सत्यत्वं सिद्ध्यति, न अन्यथा इति। तदेव तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इत्युक्तं। यदा दृष्टान्ते सर्वस्य मृद्विकारस्य मृदात्मनैव सत्यत्वं, मृदात्मनैव खलु सत्यत्वम् उच्यते तत्र। एवम् अत्रापि सर्वत्रापि एवमेव भवति इत्युच्यते। अत्र इयांश विशेषः। अत्र तदात्मानं स्वयमकुरुत इत्यस्ति। तदात्मानं स्वयमकुरुत इति। स्वयम् अकुरुत निमित्तकारणत्वम्, आत्मानम् इति उपादानकारणत्वम्। एवञ्च निमित्तोपादानयोः ऐक्यं वेदान्तसिद्धम् अत्र उक्तं भवति इत्युच्यते। अयम् एकः विषयः। एवं पूर्वे उक्तं प्रकृत्यधिकरणे परिणामात् आत्मकृतेः एवं पडवच्च। एवं रीत्या बहूनि सूत्राणि परिणामवादे एव परिवस्यन्ति, न तु विवर्तवादे इत्युच्यते। तदनन्तरम् अयं विषयः मीमांसकैः एकः विषयः उक्तः, षड्विध तात्पर्यलिङ्गानि इत्युच्यन्ते। कृतप्रकाशिकाचार्यैः अयं विषयः अभिहितः। उपक्रमोपसंहारो अभ्यासो अपूर्वता फलम् अर्थवादोपपत्तिश्च लिङ्गं तात्पर्यनिर्णये इत्युच्यते। अत्र उपक्रमः सदैव सौम्येदमग्रासीत् एकमेव द्वितीयम् इति। उपसंहारे तु ऐतदात्म्यमिदं सर्वं तदैक्षतभवस्याम् इत्येवं रीत्या भवति, तत्त्वमसि इति च भवति। अतः उपक्रमे यदा आरब्धम् उपसंहारेऽपि एवम् अवसानं स्यात्। अतः उपक्रमोपसंहारौ एकरूपेण स्थितौ
अतोपि अस्मत्सिद्धान्त वैशिष्ट्यम् अनन्तरम् अभ्यासः पुनः पुनः तत्त्वमसि ऐतदात्म्यमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति इदं वाक्यं नववारं नवकृत्वः अभ्यस्तः सद्विद्यायाम् अतः अत्र तत्त्वमसि तत्त्वमसि इति ऐतदात्म्यमिदं सर्वम् इति सः आत्मा इति च नवकृत्वः अभ्यस्तः खलु अतः अभ्यासोऽपि अस्ति तदनन्तरं चिरचिदात्मकप्रपञ्चस्य ब्रह्मविधेरणत्वं सन्मूला सौम्येमा सदायतनाः सत्प्रतिष्ठा इत्यस्य खलु एतादृशेषु वाक्येषु ऐतदात्म्यमिदं सर्वम् इत्यादिषु सर्वत्रापि ब्रह्मविधेरणत्वं प्रपञ्चस्य तद् अपूर्वविषयः एतावता अस्माभिः नैव ज्ञातं खलु एवं नियन्तृ नियाम्यभावः नैव ज्ञातः अतः अपूर्वविषयः तत्र उच्यते अतः उपक्रमोपसंहारो अभ्यासः अपूर्वम् अनन्तरं तस्य तावदेव चरं यावन्न विमोक्ष्ये अथ सम्पस्य इति फलमपि उच्यते मोक्षरूपफलमपि सद्विद्यायाः उच्यते अतः फलमपि अत्र उक्तं भवति इति कृत्वा चतुर्थः तदनन्तरम् अर्थवादः अर्थवादो नाम पितृपुत्रयोः संवादरूपः अत्र सद्विद्या संवादरूपत्वादेव अर्थवादः अर्थवादो नाम किम् ऐदिह्यकथनमेव खलु अतः पुरोवादस्यापि अर्थवादत्वम् अङ्गीक्रियते पुराकल्पः इत्युच्यते एवं रीत्या उच्यते इति कृत्वा तस्यापि अङ्गीकारः भवति अतः अर्थवादः उपपत्तिश्च भवति उपपत्तिश्च मृद्दृष्टान्तः तत्र अभिहितः अत्र मृद्दृष्टान्तवदेव अस्माकं सिद्धान्तरीत्या तत्तद्विशिष्टवेषेण कार्यकारणभावः तत्र समाहितः भवति अतः उपपत्तिश्च भवति एवञ्च उपक्रमोपसंहारो अभ्यासो पूर्वतापणम् अर्थवादोपपत्ति च लिङ्गं तात्पर्यनिर्णये इति मीमांसकैः तात्पर्यलिङ्गानि षड् यानि अभिहितानि तानि सर्वाणि अस्माकं सिद्धान्ते एव समञ्जसानि भवन्ति इति कृत्वा अत्र अनेन जीवेन आत्मना नामरूपे व्याकरवाणी इति वाक्यं वा एवं तत्त्वमसि इति वाक्यं वा अथवा एकविज्ञानेन सर्वविज्ञानप्रतिज्ञानं वा एतत् सर्वमपि अस्मत्सिद्धान्ते एव समन्वेति इत्ययं विषयः अत्र अभिहितः तदनन्तरं शोधकवाक्यानां विषये विचारः अधुना प्रस्तूयते अत्र सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यानि शोधकवाक्यानि इत्युच्यन्ते तेषां वाक्यानां कथं भवति शोधकवाक्यान्यपि निरवध्यं सर्वकल्याणगुणाकरं परं ब्रह्म शोधयन्ति यतः सर्वप्रत्यनीक आकारता बोधनेपि तत्तत्प्रत्यनीक आकारतायां भेदस्य अवर्जनीयत्वात् न निर्विशेष वस्तुसिद्धिः तत्र सर्वत्र सापेक्षत्वम् अङ्गीक्रियते सापेक्षत्वम् यत्र अस्ति तत्र निर्विशेषत्वं वक्तुं न शक्यते इति अभिप्रायः अर्थात् इदं वस्तु ब्रह्म न भवति इत्युच्यते कुतः ब्रह्म अनन्तकल्याणगुणगणं भवति परन्तु इदं वस्तु अचेतनं नीचवस्तु भवति इत्युच्यते चेत् तद् नीचवस्त्वपेक्षया ब्रह्म भिन्नं भवति इत्युच्यते अतः तद्वस्तु प्रत्यनीकाकारः ब्रह्मणि ज्ञायते प्रत्यनीकाकारः ब्रह्मणि ज्ञायते इति उच्यते चेत् तर्हि तद्वस्तु ज्ञानम् आवश्यकं वा न वा तद्वस्तु नास्ति चेत् कथं ब्रह्म प्रत्यनीकाकारवत् इति ज्ञायते भवता अत्र सत्यशब्देन जडाद् वस्तुनः प्रत्यनीकाकारं ब्रह्मस्वरूपपरम् इति भवता उच्यते तर्हि जडद्रव्यमेव नास्ति इति खलु भवतः पक्षः जडद्रव्यमेव नास्ति सर्वं मिथ्या इत्युच्यते जडद्रव्यमेव नास्ति इत्युच्यते चेत्
वस्तुतः नास्ति। तुच्छस्य वस्तुनः प्रत्यनीकाकारत्वं ब्रह्मणि अस्ति इति भवता उच्यते। तर्हि जडद्रव्यमेव नास्ति इत्युच्यते चेत् अभावस्य कथं भावे अन्वयः? तत् प्रत्यनीकत्वं कथं सिद्ध्यति? प्रत्यनीकत्वं नैव सिद्ध्यति खलु। यदा प्रत्यनीकाकारस्य जडत्वाकारं प्रत्यनीकं भवति, प्रत्यनीकं, परन्तु तदेव नास्ति इत्युच्यते भवता। शून्यं शून्यम् इति उच्यते, सर्वं शून्यं मिथ्या एव, भगवान् ब्रह्मैव सत्यम् इत्युच्यते। तर्हि तत् प्रत्यनीकम्। एवम् अस्वयं प्रकाशात् प्रत्यनीकम्। एवम् अनन्तशब्देन परिच्छिन्नवस्तुनः प्रत्यनीकपरत्वम्, परिच्छिन्नवस्तुनः प्रत्यनीकपरं ब्रह्म, एवं रीत्या भवता बोध्यते। तत् कथं सिद्ध्यति? यदा तद्वस्तु एव भवता नाङ्गीकृतं, भवता नाङ्गीकृतं चेत् कथं तत्र सिद्ध्यति इति पृच्छति आचार्यः। शोधकवाक्यान्यपि निरवध्यं सर्वकल्याणगुणाकरं परं ब्रह्म शोधयन्ति सर्वप्रत्यनीकाकारता बोधनेपि तत्तत् प्रत्यनीक आकारतायां भेदस्य अवर्जनीयत्वात्। भेदः अवर्जनीयः, भेदः अवश्यम् अस्ति एव। भेदः नास्ति इति वक्तुं न शक्यते। यदि जडद्रव्यम् अङ्गीक्रियते तदानीमेव प्रत्यनीकत्वं ज्ञातुं शक्यते। जडद्रव्यमेव नास्ति चेत् कथं प्रत्यनीकत्वं ज्ञायते? अतः जडद्रव्यस्य ब्रह्मणश्च भेदः अङ्गीकार्यः। भेदः अङ्गीक्रियते चेत् निर्विशेषत्वं नास्ति, सविशेषत्वमेव भवति। अतः निर्विशेषं ब्रह्म इति भवता कथं वक्तुं शक्यते? अतः दोषः भेदस्य अवर्जनीयत्वात् न निर्विशेषवस्तुसिद्धिः। न च ज्ञानमात्रं ब्रह्मेति प्रतिपादिते निर्विशेषज्ञानमात्रं ब्रह्मेति निश्चीयते। ननु च ज्ञानमात्रं ब्रह्म इति अस्माभिः उच्यते। अतः निर्विशेषज्ञानमात्रमेव ब्रह्म इति निश्चयते। अतः निर्विशेषं ब्रह्मैव। नैवं नैवं त्यज्यते। कुत इति चेत् सत्यं ज्ञानम् अनन्तं ब्रह्म इत्येव वाक्यमस्ति। तत्र सत्यत्वं ज्ञानत्वम् अनन्तत्वम् एतत् धर्मत्रयं तत्र अस्ति वा न वा? नास्ति इति भवता वक्तव्यं। तर्हि ज्ञानशब्देन वरं सत्यशब्देन वा अनन्तशब्देन वा किमुच्यते? भवता किमपि वक्तुं शक्यते, किमपि वक्तुं शक्यते, परन्तु तत्र किं प्रयोजनं वदतु? तदुच्यते नैवं स्वरूप निरूपण धर्म शब्दाचिः धर्ममुखेन स्वरूपमपि प्रतिपादयन्ति इति। नाम ज्ञानम् इति उच्यते चेत् ज्ञानम् इति चेत् ज्ञानिपर्यन्तं ज्ञानवान् पुरुषः इति तत्र भवति। यतः धर्मवाचि पदं धर्मिवाची भवति इत्युच्यते। धर्मिवाची एव। यतः धर्म निरूपण परं खलु तत्पदं धर्मिणमपि बोधयति इति श्लोके अङ्गीक्रियते। लोके एवमेव अस्ति, लोके अस्ति एव एवं। गुणः गुणिनः पृथक् कर्तुं न शक्यते खलु। गुणिनः गुणः पृथक् कर्तुं न शक्यते। अतः तदुच्यते धर्ममुखेन स्वरूपमपि प्रतिपादयन्ति गवादिशब्दवत् इति। गवादिशब्दवत् गौः इति उच्यते चेत् तेन गोत्वं बोध्यते। मीमांसकेन आकृतिवाच्यत्वं मीमांसकेन अङ्गीकृतम्। आकृतिवाच्यत्वं नाम शक्तिः आकृतवेव जातावेव न तु व्यक्तौ इत्युक्तम्। तर्हि अत्र व्रीहीन् प्रोक्षति इति उच्यते चेत् व्रीहीन् प्रोक्षति इत्यत्र व्रीहिषु प्रोक्षणं कर्तव्यम् उत व्रीहित्व जातौ प्रोक्षणं कार्यम्। व्रीहि जातौ प्रोक्षणं कर्तुं न शक्यते खलु। अतः व्रीहि द्रव्ये एव। अतः व्यक्तिषु
एवम् आकृति विशिष्ट व्यक्तिबोधकत्वम् इति वक्तव्यम्। अतः विशिष्टार्थबोधकत्वे एव शक्तिः, विशिष्टार्थबोधकत्वमेव शक्तित्वम् इति अङ्गीक्रियते अस्माभिः। एवं च अत्र गवादिशब्दवत् गौः इति उच्यते चेत् गोत्वविशिष्टा गौः इति वक्तव्यम्। गोत्ववैशिष्ट्यं तेन ज्ञायते सर्वत्रापि। पटः इति चेत् पटत्ववैशिष्ट्यं, गौः इति चेत् गौत्ववैशिष्ट्यं सर्वत्र एवमेव ज्ञायते। अतः तत्र नास्ति इति वक्तुं न शक्यते। तदाह सूत्रकारः तद्गुणसारत्वात् तु तद्व्यपदेशः प्राज्ञवत् इति। अत्र विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च इत्युच्यते। विज्ञानं यज्ञं तनुते इति वैदिककर्माणि, कर्माणि तनुतेऽपि च इति लौकिककर्माणि। अत्र वैदिककर्माणि विज्ञानं यज्ञं तनुते इत्युच्यते, लौकिककर्माणि कर्माणि तनुतेऽपि च इत्युच्यते। विज्ञानशब्देन केवलं ज्ञानमेव करोति इत्यर्थः। ज्ञानमेव करोति इति उच्यते चेत् कथम् अन्वेति? केवलज्ञानस्य कर्तृत्वमस्ति वा? अतः तद् न भवति खलु इति चेत्, परन्तु ज्ञानमेव अत्र उक्तं, विज्ञानं यज्ञं तनुते इति। अतः विज्ञानमेव आत्मा इति ते। अत्र अद्वैतिनः, बौद्धाः, साङ्ख्याश्च एते त्रयः अपि ज्ञानमेव आत्मा इति अङ्गीकुर्वन्ति, ज्ञानमेव आत्मा इति अङ्गीकुर्वन्ति। वयं ज्ञानगुणकः ज्ञानस्वरूपस्य आत्मा इति वयम् अङ्गीकुर्मः। नैयायिकाः अपि ज्ञानाधिकरणकम् आत्मा इति ते अङ्गीकुर्वन्ति। तदस्तु। अत्र ज्ञानमेव आत्मा इति अङ्गीक्रियते चेत् विज्ञानं यज्ञं तनुते इत्यस्ति, अतः तद् समन्वयति अस्माकं सिद्धान्ते। भवतां पक्षे तु नैव समन्वयति इति तेषाम् आक्षेपः। तदर्थम् उक्तं तद्गुणसारत्वात् तु तद्व्यपदेशः प्राज्ञवत् इति। प्राज्ञशब्देन अत्र परमात्मा, आनन्दशब्देन तेन सर्वज्ञः इत्युच्यते। तदापि आनन्दो ब्रह्मेति विजानात् इत्यस्ति। एवं गुणवाचकशब्देन गुणिवाचित्वं, गुणिपर्यन्तत्वं तत्र गृह्यते। अत एव तद्गुणसारत्वात् तु तु इत्यनेन स्वयं प्रकाशत्वमपि अङ्गीकृतं। तद्गुणसारत्वात् तु तद्व्यपदेशः, विज्ञानव्यपदेशः। यदि विज्ञानमेव करोति इति वक्तव्यं तर्हि अहङ्कारः इति स्यात्। अहङ्कारः इति चेत् विज्ञानेन न चेत् निर्देशविपर्ययः इति सूत्रकथा एव स्वयं सूत्रितम्। अतः विज्ञानेन इति वक्तव्यं स्यात्। अतः तद्गुणसारत्वात् तु तद्व्यपदेशः प्राज्ञवत् इति ज्ञाधिकरणे अभिहितम् इति। ज्ञानगुणसारत्वात् आत्मनो ज्ञानमिति व्यपदेशः इति। यदा प्राज्ञेन ब्रह्मणा विपश्चिता यः सर्वज्ञ, केषुचित् कोशेषु नास्ति, केषुचित् कोशेषु अस्ति इदं वाक्यं। ब्रह्मणा विपश्चिता यः सर्वज्ञः सर्वविदिः इति सर्वज्ञे एव ज्ञानगुणसारत्वात् सत्यं ज्ञानम् इति व्यपदिश्यते, सत्यं ज्ञानम् इति उच्यते। अतः सत्यं ज्ञानमिति ब्रह्मणः अपि व्यपदेशः अस्ति, जीवस्यापि ज्ञानमित्यस्ति। परन्तु तस्मात् मनोमयात् अन्योन्तरात्मा विज्ञानमयः इत्युच्यते। विज्ञानमयः इति, आनन्दमयः इत्युच्यते। मयट् प्रत्ययः तत्र प्राचुर्यार्थः इति सिद्धान्तितः। एवञ्च प्राणमयत्वं तत्र स्वार्थे भवति मयट् प्रत्ययः, विकारार्थे अन्नमयः इति भवति। परन्तु विज्ञानमये आनन्दमये च प्राचुर्यार्थे मयट् प्रत्ययः प्रयुक्तः इति विकारसिद्धान्येन प्राचुर्यात् इत्युक्तम्। अतः आनन्दमय एव परमात्मा, आनन्दः धर्मः, ज्ञानं धर्मः, विज्ञानमय एव जीवः, परन्तु विज्ञानं तु तस्य धर्मः इत्युच्यते। अतः सत्यं ज्ञानमिति व्यपदिश्यते। यावदात्मभावित्वाच्च न दोषः इति च
यावदात्मभावित्वाच्च इत्यपि तत्र उक्तम्। अतः यावदात्मभावित्वाच्च इत्यनेन किमुच्यते? आत्मा यावत् कालमस्ति आत्मा नित्यः, अतः ज्ञानं सर्वदा अस्ति। न विज्ञातुः विज्ञातेः विपरलोपो विद्यते इत्यपि श्रुतिरस्ति। विज्ञातुः विज्ञातेः विपरलोपो न विद्यते इत्यस्ति। अतः द्वयोः सम्बन्धः नित्यः। अत्र अयं विषयः मीमांसकैः औत्पत्तिकसूत्रे एवम् उक्तम्। औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः इत्युक्तम्। शब्दार्थसम्बन्धः नित्यः इति अङ्गीकृतः। शब्दार्थसम्बन्धः नित्यः इति चेत् सिद्धान्तेपि अङ्गीक्रियते एव। शब्दार्थसम्बन्धः नित्य एव, तत्र सन्देहः एव नास्ति। शब्दार्थसम्बन्धः नित्य एव भवति। एवं ज्ञानवतोः सम्बन्धोऽपि नित्यः। अनन्याराघवेनाहं भास्करेण प्रभायत इत्युक्तं भगवत्या सीतया, तद्वत् अत्रापि तया विना सः न तिष्ठति, तेन विना सा नैव भवति, नाम अनन्यादीन कल्याणं तत् एवमेव अत्र भवति इत्युच्यते। अतः ज्ञानं ज्ञानवता सर्वदा भवति इत्युच्यते। अतः नित्यत्वमेव तयोः सम्बन्धः। अतः धर्मधर्मिभावः भवति इत्युच्यते। अतः यावदात्मभावित्वाच्च न दोषः इति सूत्रकारैरेव स्वयम् अभिहितम्। एवमेव ज्ञोत एव इत्यपि अनुगृहीतम्। एतत् सर्वं जीवस्वरूपमेव तत्र उच्यते। जीवस्वरूपशोधनसमये ज्ञोत एव इत्यारभ्य एतावत्पर्यन्तं 14 सूत्रेषु सूत्रकारेण वर्णितं। परन्तु तत्र अदृश्यत्वादिगुणको धर्मोक्तेः इत्यत्र धर्मोक्तेः इत्यनेन यः सर्वज्ञः सर्ववित् इत्यभिहितम्। यः सर्वज्ञः सर्ववित् इति तत्प्रकरणे एव, मुण्डकप्रकरणमेव तत्र विचारितं। तत्र यः सर्वज्ञः सर्ववित् इति वाक्यम् उदागतं भगवता भाष्यकृता धर्मोक्तेः इत्यत्र। एवञ्च सर्वज्ञत्वं सर्ववित्वं च अत्र सर्वज्ञः सर्ववित् द्वयोः अर्थः ज्ञायते वा? सर्वे सर्वज्ञो नाम सर्वज्ञः सर्वं जानाति इति, सर्वं सर्ववित् नाम सर्वं वेत्ति इति सर्वे अवगच्छन्ति। परन्तु श्रुतप्रकाशिकायां सर्वं जानाति इति सर्वज्ञः, सर्वं विन्दते इति सर्ववित् अवाप्तसमस्तकामः इत्यपि अर्थः अभिहितः श्रुतप्रकाशिकायाम्। अतः उभाभ्यामपि मार्गः, यदि सर्वज्ञः सर्ववित् इति उच्यते चेत् अवच्छेद्यः भवति। सर्वज्ञः समष्टिसृष्टिवेत्ता, सर्ववित् व्यष्टिसृष्टिवेत्ता इत्येवं रीत्या अवच्छेदः कार्यः। परन्तु एवम् अवाप्तसमस्तकामत्वम्, एवं सर्वज्ञत्वम् एवम् अङ्गीक्रियते चेत् दोषः नैव भवति। अतः पौनरुच्यं नास्ति, एवम् अवच्छेद्यत्वं नास्ति इति श्रुतप्रकाशिकायाम् अभिहितम्। एकस्यां सभायाम् अनुगृहीतं श्रीवत्साङ्गाचार्यैः, ताताचार्यैः, वरदाचार्यैश्च अयं विषयः अभिहितः। तदानीं ज्ञातः, मया किं ज्ञायते तदानीम्। अतः अत्र एतावता धर्मनिरूपणे धर्मपदप्रयोगेन धर्मी अपि ज्ञातः भवति। एवञ्च धर्मधर्मिणोः सम्बन्धः नित्यः भवति। ज्ञानमेव आत्मा इति तेन यदुक्तं तत् न घटते। ज्ञानमेव आत्मा इति उच्यते चेत् इतरासां श्रुतीनां विरोधः भवति। अत एव आरम्भणाधिकरणे तत्तद्वाक्यैकदेशस्वरसहितमुदा कल्पयन्तस्तु मुग्धाः इति आचार्यैः निरस्ताः ते। सर्वश्रुत्यैकरस्य प्रणयिभिः इत्युक्तं। सर्वश्रुत्यैकरस्यं तावत् अस्माकं सिद्धान्त एव सर्वं भवति।
अतः सर्वश्रुत्यैकरस्यमस्मत् सिद्धान्ते उच्यते इति कृत्वा विरोधः नास्ति। तदर्थम् एतावता ग्रन्थेन आचार्यैः अभिहितम्। तदनन्तरं ज्ञानेन धर्मेण स्वरूपमपि निरूपितं न ज्ञानमात्रं ब्रह्मेति। अतः ज्ञानेन धर्मेण, अतः ज्ञानं धर्म एव भवति आत्मनः इत्युच्यते। आत्मनः धर्म एव इति उच्यते इति तेन कोऽर्थः इति चेत् ज्ञानं स्वाश्रयं विना न तिष्ठति इत्यर्थः। अत एव प्रत्यक्त्वम् आत्मनः धर्मभूतज्ञानस्य तु पराक्त्वमेव अत्र, यतः परस्मै एव भासते, अतः स्वयं प्रकाशते, परस्मै च भासते, अतः पराक्त्वमपि अस्ति ज्ञाने। आत्मनि तु प्रत्यक्त्वमेव अस्ति, यतः स्वस्मै भासमानत्वं मात्रम् अस्ति, स्वस्मै भासमानत्वं मात्रमेव अस्ति इति कृत्वा प्रत्यक्त्वं प्रत्यगात्मा इति जीवस्य व्यवहारः भवति इत्युच्यते। एवं ज्ञानेन धर्मेण स्वरूपमपि निरूपितम्, अतः न ज्ञानमात्रं ब्रह्मेति। तर्हि कथमिदम् अवगम्यते? एवं ज्ञानमात्रं ब्रह्म इति नास्ति, ज्ञानवान् इल ज्ञानवत् ब्रह्म इति कथम् अवगम्यते इति चेत् यः सर्वज्ञः सर्ववित् यस्य ज्ञानमयं तपः इत्येव वाक्यमस्ति इत्यादि ज्ञातृत्वश्रुतेः। ज्ञातृत्वं तावत् श्रुतिसिद्धं भवति, ज्ञातृत्वं श्रुतिसिद्धं। तत्र ब्राह्मादिकरणं चतुर्थपादे ब्राह्मेण जीवनिः उपन्यासाद्यः चेतन्मात्रेण तदात्मकत्वात् इत्योर्लोमिः एवम् उपन्यासात् पूर्वभावादविरोधं बादरायणः इत्यस्ति। तत्र यथा सैन्धवगणः अनन्तरो बाह्यः कृष्णः रसगण एव प्रज्ञानगण एव विज्ञानगण एव इत्यादि वाक्यम् औडुलोमि महर्षिणा उदाहृतानि। तत्र एवमुपन्यासात् पूर्वभावात् अविरोधं बादरायणः इति अत्र सूत्रकृता अभिहितम्। भगवता भाष्यकृता अयं विषयः, तत्र एकः विषयः उक्तः। अत्र उदाहरणं पश्यतु। यदा सैन्धवगणः अनन्तरः अबाह्यः कृष्णः रसगण एव इति, अत्र कोऽर्थः इति चेत् नाम लवणखण्ड एव खलु, सैन्धवगणशब्देन लवणखण्डः उच्यते। लवणखण्डे वयं जिह्वायां स्थापयामश्चेत् रसः अनन्तरः अबाह्यश्च, नाम बाह्ये अन्तः च एकरूप एव रसः भवति, तत्र भिन्नभिन्नरसः नास्ति। तत्र उदाहरणमपि प्रदर्शितम् आचार्यैः भाष्यकृद्भिः। आम्रफलं चर्मदृष्ट्या तत्र स्वादु न भवति, चर्म आम्रफलस्य चर्म स्वादु न भवति, परन्तु फलं स्वादु भवति। परन्तु तत्र बीजमस्ति खलु, बीजे तु तत्र तादृशं स्वादुतमत्वं नैव भवति, माधुर्यं न भवति। अतः तत् स्थलभेदेन देशभेदेन एकस्मिन्नेव फले रसाः भिद्यन्ते, परन्तु अत्र लवणखण्डे तु एवं नास्ति, रसः एकरूप एव भवति, अनन्तरः अबाह्यः कृष्णः रसगण एव इत्युक्तम्। एवं आत्मनि ज्ञानस्वरूपम् अङ्गीक्रियते, ज्ञानस्वरूपमेव आत्मा इति अङ्गीक्रियते। ज्ञानस्वरूपमेव आत्मा इति उच्यते चेत् स्वरूपे जाड्यं क्वापि न भवति, जाड्यं क्वापि न भवति, सर्वत्र ज्ञानमेव अस्ति। अतः तत्र यतः तत्र उदाहरणे
लवणकण्डः कृष्णः रसगण एव इत्युक्तं तर्हि तत्र दार्ढ्यमस्ति वा न वा दार्ढ्यरूपेण चतुररूपेण एवमस्ति खलु तद् नास्ति इति वक्तुं शक्यते वा तत्र भाष्यकारैः पृष्टम् अतः अत्र एवमेव विज्ञानगण एव कृष्णः प्रज्ञानगण एव इति उच्यते चेत् ज्ञानस्वरूपत्वम् अङ्गीक्रियते सत्यं तर्हि तस्य ज्ञातृत्वं नास्ति इति अर्थो वा यतः ब्राह्मेण जैमिनिः उपन्यासादिभ्यः एष आत्मा भगवत्मा जरो मृत्युः इत्यादिकं सर्वं ज्ञातृत्वनिरूपणपरं तत् चितितन्मात्रेण इति तु ज्ञानस्वरूपपरं तत् एतद्द्वयमपि एवमुपन्यासात् पूर्वभावात् अविरोधं बादरायणः इति एतद्द्वयमपि अङ्गीक्रियते सूत्रकृता अतः अत्र ज्ञातृत्वमपि अस्ति ज्ञानस्वरूपमपि अस्ति यद् श्रुतौ स्पष्टम् उक्तं कथमिदम् अवगम्यते इति चेत् यः सर्वज्ञः सर्वविद् इत्यादि ज्ञातृत्वश्रुतेः परास्य शक्तिर्विविधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च स्वाभाविकी ज्ञानं स्वाभाविकं बलं स्वाभाविकी क्रिया सर्वं स्वाभाविकी ज्ञानं स्वाभाविक तर्हि क्रिया बलं ज्ञानम् एतत् सर्वं पृथक् पृथक् श्रुतं भवति तत् कथं भवता निषिध्यते इति पृच्छते आचार्यैः एवं विज्ञातारमरे केन विजानीयात् अरे विज्ञातारं केन विजानीयात् केन विज्ञातारं केन नाम अस्माभिः नैव द्रष्टुं शक्यते साधारण चक्षुषा अस्माभिः द्रष्टुं नैव शक्यते ज्ञानचक्षुषा एव द्रष्टुं शक्यते योगेनैव द्रष्टुं शक्यते इत्युच्यते अत्र इत्यादि श्रुतिशत समधिगतमिदम् एवं धर्मेण स्वरूपमपि निरूपितमिति श्रुतिशत समधिगतमिदम् ज्ञानस्य धर्ममात्रत्वात् धर्ममात्रस्य एकस्य वस्तुत्व प्रतिपादन अनुपपत्तेश्च इति अत्र प्रभावद्रव्यं प्रभा तावत् पृथक् तिष्ठति वा अधुना सूर्यः अत्र अस्ति अधुना अतः सूर्यकिरणानि अस्माभिः दृश्यन्ते यदि अस्तमितः सूर्यः तदानीं किरणानां दर्शनं कथं सूर्यः अस्ति चेदेव किरणानामपि सद्भावः किरणानि न सन्ति चेत् अत्र नैव भवति इत्युच्यते अतः तत्र उच्यते ज्ञानस्य धर्ममात्रत्वात् ज्ञानं धर्ममात्रं न तु धर्मी धर्ममात्रस्य एकस्य वस्तुत्वप्रतिपादन अनुपपत्तेश्च केवलं धर्मः पृथक् न तिष्ठति तत्र उक्तं श्रीमद्भाष्ये महासिद्धान्ते सिद्धिः सिद्ध्यति वा न वा सिद्ध्यति चेत् कस्य कं प्रतीति वक्तव्यं पुत्रादिवत् इति पुत्रः इति उच्यते चेत् कं प्रति पुत्रः इत्येवं रीत्या वक्तव्यम् अतः धर्मधर्मिभावः सर्वत्र भवति बौद्धैः एकतर अपन्नवः कृतः धर्मो वा मास्तु धर्मी वा मास्तु एकमेव अलम् इति तद्वयमपि न भवति धर्मोऽपि अस्ति धर्मी अपि अस्ति धर्मेण विना धर्मी न तिष्ठति धर्मिणा विना धर्मस्य सद्भावः एव नास्ति अतः द्वयोरपि एककालवर्तित्वमेव भवति इत्युच्यते अतः सत्यज्ञानादिपदानि स्वार्थभूत ज्ञानादि विशिष्टमेव ब्रह्म प्रतिपादयन्ति स्वार्थमेव नाम विशिष्टमेव ब्रह्म प्रतिपादयन्ति स्वार्थं न त्यजन्ति इमे शब्दाः परन्तु विशिष्टं ब्रह्मापि न त्यजन्ति अतः स्वार्थभूत ज्ञानादि विशिष्टमेव ब्रह्म प्रतिपादयन्ति अतः तत् त्वम् इति द्वयोरपि पदयोः स्वार्थप्रहाणेन अयं दोषः किमिति नाम भवता तत्शब्देन त्वं शब्देन समानाधिकरण्यं स्वरूपैक्यम् उच्यते इति वक्तव्यं तर्हि तत्शब्देन किमुच्यते भवता
एवं त्वं शब्देन किमुच्यते द्वयोः शब्दयोः अर्थः कः इति भवता वक्तव्यं केवलं स्वरूपमात्रम् उच्यते इति चेत् तदानीं दोषः भवति तर्हि एकेनैव पदेन अलं स्वार्थत्यागः कृतः स्वार्थप्रहाणं तत्र भवति तच्छब्देन अस्माभिः किमुक्तं तच्छब्देन जगत्कारणत्वं जगदात्मकत्वम् एवं रीत्या सर्वम् उक्तम् अस्माभिः त्वं शब्देन तु जीवान्तर्यामित्वम् उक्तम् एतद्द्वयमपि तत्र भवति इति अस्माभिः उक्तं भवद्भिः किमुच्यते अत्र तद् इत्यनेनापि ब्रह्मैव त्वम् इत्यनेनापि ब्रह्मैव तत्र तु प्रवृत्तिनिमित्तभेदः नास्ति इत्येव उच्यते भवद्भिः तर्हि स्वार्थत्यागः भवति द्वयोरपि पदयोः स्वार्थप्रहाणेन निर्विशेष वस्तुस्वरूप उपस्थापनपरत्वे मुख्यार्थपरित्यागः भवति इत्युच्यते मुख्यार्थपरित्यागो नाम अत्र उद्दालकः श्वेतकेतुं प्रति उपदिशति अत्र श्वेतकेतुः कः पुत्रः शिष्यः शिष्यस्य कृते गुरुणा उपदिश्यते तर्हि निर्विशेषं वस्तु यदि जानाति वा सः जानाति वा न वा यदि जानाति तर्हि शास्त्रारम्भः कथं भवति कथमयम् उपदिशति अयं विषयः गीताभाष्य आरम्भे द्वितीयाध्याय आरम्भे एव अयं विषयः तेषां शास्त्रारम्भे एव न सिद्ध्यति यदि गीताभाष्ये प्रबोधितम् एवञ्च अत्र कथं मुख्यार्थः कथः भवति अन्यच्च श्वेतकेतुः अत्र सद्विद्या तावत् प्रधानविद्या भवति सद्विद्या स्वरूपं ज्ञातं चेत् तत्त्वमस्य अर्थः ज्ञातश्चेत् तेन जीवन्मुक्तः प्राप्तः स्यात् जीवन्मुक्तः सः भवेत् जीवन्मुक्तश्चेत् तेन किं वक्तव्यम् इति चेत् भवानपि नास्ति अहमपि नास्मि किमपि नास्ति इत्येव वक्तव्यम् एतादृशसृष्टिप्रकरणे प्रतिपादनं किमर्थम् इति उच्यते अतः मुख्यार्थपरित्यागश्च इति अधुना अवकाशः दीयते वा पञ्चनिमेषाः सरि अधुना 4:11 तत् समाधिश्च अभिधीयते अत्र ननु ऐक्यतात्पर्यनिश्चयात् न लक्षणादोषः अत्र स्वरूपैक्यमेव निश्चितं जीवब्रह्मणोः जगद्ब्रह्मणोः स्वरूपैक्यं निश्चितं चेत् तत्र लक्षणा मास्तु कुतः इति चेत् प्रत्यभिज्ञायां भवता कथं गृह्यते इति पृच्छन्ति स्वयं देवदत्तः इति एकं वाक्यं तद् सा च प्रत्यभिज्ञा भवति सः अयं देवदत्तः सः इति तत्तांशः अयम् इति इदं त्वांशः तत्ता इदं त्वांशाभ्याम् एक एव गृह्यते एक एव देवदत्तः अत्र गृहीतः अतः तत्तांशेनापि इदं त्वांशेनापि एक एव गृह्यते इति निर्णीतः खलु निश्चितः अतः अत्र लक्षणा नास्ति द्वयोरपि ऐक्यात् यथा सोऽयं देवदत्तः इत्यत्र प्रत्यभिज्ञा ऐक्यं बोधयति एवम् अत्रापि सदैव सौम्य इदमग्र आसीत् एकमेव अद्वितीयं तत्त्वम् इत्यपि तत्त्वमसि इत्यत्रापि एकमेव निर्णीयते ऐक्यमेव भवति तद् इतरं किमपि नास्ति एवं रीत्या ते वदन्ति अत्र पश्यन्तु ननु ऐक्यतात्पर्यनिश्चयात् न लक्षणादोषः स्वयं देवदत्त इतिवत् यथा सः अयम् इत्यत्र सः इति शब्देन देशान्तर कालान्तर संबंधी पुरुषः प्रतीयते ह्यः दृष्टः पुरुषः अन्यस्मिन् नगरे अन्यस्मिन् प्रदेशे दृष्टः सः प्रतीयते सः इति अयमिति च सन्निहित देश वर्तमान काल संबंधी इदं त्वांशः सन्निहित कालं सन्निहित देशं च बोधयति अतः तत्संबंधी पुरुषः अधुना ज्ञायते तदा च तयोः
सामानाधिकरण्येन ऐक्यं प्रतीयते खलु सामानाधिकरण्येन ऐक्यमेव अत्र प्रतीयते तत्र एकस्य युगपत् विरुद्ध देश काल संबंधितया प्रतीतिः न घटते विरुद्ध काल संबंध नाम सः इति व्यवहित देशः व्यवहित कालः अयम् इति सन्निहित देशः सन्निहित कालः अतः परस्परं भेदः अस्ति विरोधः भवति एवञ्च द्वयमपि न घटते खलु प्रतीतिः तत्सम्बन्धितया विरुद्धकाल विरुद्धदेश एकस्यैव पुरुषस्य सम्बन्धः नैव घटते इति द्वयोः पदयोः स्वरूपमात्र उपस्थापनपरत्वं केवलं स्वयं देवदत्तः इत्यत्र देवदत्तस्वरूपमात्र प्रतिपादनपरत्वम् अङ्गीक्रियते एवम् अङ्गीक्रियते चेत् सर्वं समञ्जसम् ऐक्यमेव तत्र भवति तत्र कालः गतः देशः गतः केवलं देवदत्तस्वरूपमात्रं तत्र स्थितम् अतः अत्रापि जीवस्वरूपमपि गतं ब्रह्म इत्येतदपि गतं केवलं ज्ञानमात्रमस्ति ज्ञानमात्रम् आत्मा अतः स्वरूपैक्यम् एतदेव सदैव सौम्येदमग्र आसीत् एकमेव द्वितीयं तत्त्वमसि इत्यादि वाक्यैः प्रतिपाद्यते इति तैः उच्यते अतः घटते इति द्वयोः पदयोः स्वरूपमात्र उपस्थापनपरत्वं स्वरूपश्च ऐक्यं प्रतिपद्यते इति चेत् नैतदेवम् स्वयं देवदत्तः इत्यत्रापि लक्षणागन्धो न विद्यते लक्षणागन्धः नास्ति कुतः विरोधाभावात् विरोधः नास्ति यतः देशभेदात् कालभेदात् विरोधः कथं भवति एकस्य पुरुषस्य एक एव पुरुषः अस्मिन् देशे दृष्टः तस्मिन् देशेपि दृष्टः एकस्मिन्नेव काले इति उच्यते चेत् तदानीं विरोधः देवदत्तः ह्यः मया दृष्टः अद्यापि दृश्यते इत्येव खलु व्यवहारः अतः तत्र विरोध एव नास्ति विरोधगन्ध एव नास्ति इत्युच्यते अतः लक्षणागन्धः न विद्यते विरोधाभावात् यतः एकस्य भूत वर्तमान क्रियाद्वय संबंधः न विरुद्धः अत्र भूतकाल क्रिया संबंधः वर्तमानकाल क्रिया संबंधः एवं देश संबंधश्च न विरुद्धः तत्र एकस्मिन्नेव काले भवति इति उच्यते चेदेव खलु विरोधः सः नास्ति अतः देशान्तरस्थितिर्भूत्वा सन्निहितदेशस्थितिः वर्तते इत्युच्यते प्रथमं देशान्तरस्थितिः अयं च सः इति तत्तांशेन उच्यते सन्निहितदेशस्थितिस्तु इदं त्वांशेन उच्यते अयम् इति अतः भूतवर्तमान क्रियाद्वय संबन्धितया ऐक्यप्रतिपादनम् अविरुद्धम् ऐक्यप्रतिपादनं नैव विरुद्धं भवति एकेनैव लक्षितेन विरोधपरिहारात् नैव देशद्वय विरोधश्च कालभेदेन परिकृतः द्वेषद्वय विरोधश्च कालभेदेन ह्यः दृष्टः अद्य दृश्यते एवञ्च कालभेदः अस्ति देशभेदोऽपि कालभेदेन परिहृतः अतः विरोधो नास्ति लक्षणायामपि न द्वयोरपि पदयोः लक्षणासमाश्रयणम् अत्र एकस्य अयम् इदं त्वांशस्य वा तत्तांशस्य वा लक्षण आश्रियते चेदपि अलम् न तु द्वयोरपि पदयोः लक्षणाश्रयणं मास्तु कुतः एकेन लक्षणाश्रयणेनैव तत्सिद्धे सति किमर्थं लक्षणाद्वय आश्रयणम् इति पृच्छ्यते तदपि न भवति यतः एकेनैव लक्षितेन विरोधपरिहारात् एकं पदं लक्षितं चेदपि विरोधपरिहारः भवति नाम इदं शब्देनैव अयम् इति पदेनैव देवदत्तस्य ऐक्यं ज्ञायते तर्हि सः इत्यस्य लक्षणास्तु इति स्यात् परन्तु लक्षणाभाव एव उक्तः अस्माकं सिद्धान्ते लक्षणा नास्ति यतः देशभेदः कालभेदः अतः विरोध एव नास्ति इति कृत्वा लक्षणा आश्रयणं किमर्थम् अतः लक्षणाभाव एव उक्तः देशान्तरसम्बन्धितया
भूतस्यैव अन्यदेशसम्बन्धितया वर्तमानत्व अविरोधात् देशान्तरसम्बन्धितया पूर्वम् एकस्मिन् देशे स्थितः अधुना तु अन्यस्मिन् देशे दृश्यते अतः देशसम्बन्धः कालभेदेन परिहृत एव अतः दोषः कुत्र अस्ति एवञ्च लक्षणाश्रयणं किमर्थं भवति तत् पृच्छ्यते देशान्तरसम्बन्धितया भूतस्यैव भूतकाले देशान्तरसम्बन्धः ज्ञातः अधुना वर्तमानकाले तु अस्मिन् देशे सन्निहितदेशे दृश्यते अतः तत्र विरोधः नास्ति अन्यदेशसम्बन्धितया वर्तमानत्व अविरोधात् वर्तमानत्वं नैव विरुद्धं भवति अतः अत्र प्रत्यभिज्ञाम् उदाहृत्य तत्र ऐक्यम् अङ्गीकृतं लक्षणया एवं सदैव सममेदमग्र आसीत् एकमेव द्वितीयम् इत्यत्र तत्त्वमसि इत्यादि स्थलेष्वपि ऐक्यमस्तु स्वरूपैक्यमस्तु इति प्रष्टुं न शक्यते अतः विरोधः भवतां पक्षे इत्युच्यते एवम् अत्रापि तत्र प्रत्यभिज्ञायां स्वयं देवदत्तः इत्यत्र समाधिः अभिहितः अत्र तु प्रकृते कथम् इति निरूपयन्ति आचार्याः एवम् अत्रापि जगत्कारणभूतस्यैव परस्य ब्रह्मणः जीवान्तर्यामितया जीवात्मकत्वम् अविरुद्धम् इति प्रतिपादितम् जगत्कारणभूतं ब्रह्म तर्हि कारणावस्था सा कारणावस्था जगत्कारणत्वम् इत्येतत् तस्य ब्रह्मणः जीव अन्तर्यामितया जीवात्मत्वम् अविरुद्धम् जीवात्मत्वं जीवात्मा भवति क्षेत्रज्ञं चापि मां विद्धि इति उच्यते चेत् कोऽर्थः क्षेत्रज्ञस्यापि शरीरी अहम् इत्यर्थः अत्र च इत्यस्ति क्षेत्रज्ञं चापि च इत्यस्ति च इत्यस्य तु एवम् अर्थः अभिहितः भाष्यकारैः क्षेत्रस्यापि मम शरीरत्वं मां प्रति शरीरत्वम् अङ्गीकरोतु जानातु इति अतः क्षेत्रज्ञस्यापि अहं शरीरी अन्तर्यामी क्षेत्रस्यापि अहं शरीरी इति एवञ्च तदुक्तमत्र जीवान्तर्यामितया जीवात्मत्वम् अविरुद्धम् इति प्रतिपादितम् यथा भूतयोरेव हि द्वयोः ऐक्यं सामानाधिकरण्येन प्रतीयते यथा भूतयोरेव नाम कोऽर्थः यद्विशेषणविशिष्टं यद्वस्तु तद्विशेषणविशिष्टमेव ग्राह्यं भवति न तु तत् त्यक्त्वा केवलं स्वरूपमात्रं विशेष्यमात्रग्रहणं नैव घटते इत्यर्थः अतः यथा भूतयोरेव यद्विशेषणविशिष्टयोः वस्तुनोः ग्रहणं तत्परित्यागेन स्वरूपमात्रग्रहणं न समञ्जसम् अतः द्वयोः यथा भूतयोरेव हि द्वयोः ऐक्यं सामानाधिकरण्येन प्रतीयते तत्र उक्तं श्यामः युवकः देवदत्तः इत्युच्यते श्यामः युवकः देवदत्तः सज्जनः इति उच्यते चेत् तत्र यौवनावस्था एवं गुण सज्जनत्वं गुण प्रतिपादकं सज्जनत्वपदं गुणप्रतिपादकम् एवं श्यामः तद्वर्णरूपप्रतिपादकपरं देवदत्तः व्यक्तिप्रतिपादकं यत् पदानि चत्वारि सन्ति येषु चतुर्षु पदेषु वैशिष्ट्यं ज्ञायते एकैकस्य पदस्य प्रवृत्तिनिमित्तं तावत् स्पष्टं ज्ञायते अस्माभिः प्रवृत्तिनिमित्तभेदः ज्ञायते एव प्रवृत्तिनिमित्तभेदः ज्ञायते चेत् तदनुगुणमेव अस्माभिः वक्तव्यम् अत्र तत्र विशेषणानि त्यक्त्वा केवलं देवदत्तरूप आत्मस्वरूपमात्रं गृह्यते इति उच्यते चेत् तत्र विरोधः भवति इतरेषां पदानां का गतिः इति भवति अतः अत्र सामानाधिकरण्येन द्वयोः ऐक्यं प्रतीयते तच्छब्देन यः विषयः उक्तः त्वं शब्देन यः अर्थः उक्तः द्वयोरपि अत्र एकार्थत्वम् अङ्गीकर्तव्यम् एकार्थत्वं नाम एकविशेष्य प्रतिपादकत्वं न तु केवल स्वरूप प्रतिपादकत्वं न
इति वक्तव्यम् अत्र तदुच्यते तत्परित्यागेन स्वरूपमात्रे ऐक्यं न सामानाधिकरण्यार्थः तदुक्तं कैयटवृत्तिः भिन्नप्रवृत्तिनिमित्तानां शब्दानाम् एकस्मिन्नर्थे वृत्तिः सामानाधिकरण्यम् इति हि तद्विदः यदि शाब्दिकाः इति तत्र अस्ति भाष्ये अत्र यदि हि तद्विदः इति वेदार्थसङ्ग्रहे भिन्नप्रवृत्तिनिमित्तानां शब्दानाम् एकस्मिन् अर्थे एकस्मिन् विशेष्ये भिन्नप्रवृत्तिनिमित्तानाम् अविरुद्धानां विशेषणानाम् एकस्मिन् अर्थे विशेष्ये वृत्तिः तत्र अन्वयः अयमेव सामानाधिकरण्यम् इति उच्यते अतः तादृश अन्वयः वक्तव्यः अस्माभिः तत्त्वं पदयोः कथम् अन्वयः इति सुष्ठुः प्रतिपादितः परन्तु तत्र विरोधः भवद्भिः प्रदर्श्यते स च नैव घटते कुत इति चेत् भवतां पक्षे एव विरोधः सर्वं कल्पनीयं भवद्भिः अविद्या कल्पनीया तदनन्तरमेव आगच्छति अविद्या कल्पनीया भवति श्रुतेः अपार्थः वक्तव्यः श्रुतेः यथा श्रुतार्थः त्याज्यः एवं सामानाधिकरण्यस्वरूपमेव परित्यक्तं भवति एतादृशाः कोलाहलाः भवतां पक्षे सन्ति अस्माकं पक्षे तु कस्यापि अर्थस्य परित्यागो न भवति मुख्यार्थ एव अस्माभिः अङ्गीकृतो भवति मुख्यार्थस्यैव साधनात् सर्वं सामानाधिकरण्यं समञ्जसं भवति अस्माकं सिद्धान्ते अतः इयमेव गतिः सर्वात्मना आश्रयणीया न तु विपरीततया यदि तदर्थं एतावान् निबन्धः आचार्यैः अनुगृहीतः अस्मद् गुरुपरम्परायै नमः श्वः पश्यामः आचार्याः कश्चन सन्देहः इदानीं शब्दार्थयोः सम्बन्धः नित्यः इति प्रतिपन्नः शब्दार्थयोः सम्बन्धः नित्यः एव खलु अनित्यः इति केनापि उच्यते वा आम् नैयायिकैः उच्यते शब्दार्थयोः सम्बन्धः अनित्यः इति शब्दार्थसम्बन्धः अनित्यः इति तेषां पक्षे कथम् अनित्यत्वं कथं सिद्ध्यति शब्दार्थयोः शब्द एव सृज्यते शब्दः सृज्यते अर्थस्य सृज्यते इति शास्त्रदीपिकायां पार्थसारथिमिश्रैः बहुधा खण्डितम् ईश्वर एव शब्दं सृष्ट्वा अर्थं च सृष्ट्वा तत्सम्बन्धं च सृजति इति उच्यते चेत् तादृश ईश्वर एव मास्तु इति खण्डयन्ति आचार्याः पार्थसारथिमिश्राः अतः शब्दार्थसम्बन्धः अनित्यः इति तेषां पक्षः अतः तेषां पक्षः एवं सिद्धान्ते एवं नास्ति मीमांसकसिद्धान्तः अस्माभिः अङ्गीक्रियते एव शब्दार्थसम्बन्धः शब्दः अनित्यः एव अस्माकं सिद्धान्ते परन्तु शब्दः अनित्यः शब्दार्थयोः सम्बन्धः नित्यः एव अस्माकं सिद्धान्ते परन्तु तेषां नैयायिकपक्षे एवं भवति शब्दः अनित्यः इति वदन्ति ते नैयायिकाः अपि एवमेव वदन्ति शब्दनित्यत्वाधिकरणं मीमांसकैः उक्तं शब्दस्य नित्यत्वमेव अङ्गीकृतं कुत इति चेत् वेदस्य येन केनापि प्रकारेण यथा दोषः न प्रसज्यते तदा वेदप्रामाण्यं स्थापनीयं यदि शब्दः अनित्यः इति स्यात् तदानीं एतादृशाः दोषाः प्रभवेयुः तत् खण्डनार्थमेव तस्यैः शब्दनित्यत्वम् उक्तं तदर्थमेव पूर्वम् उक्तं खलु तस्मात् ईशोप अध्यापकोणः परमतचकितैः शब्दनित्यत्वमुक्तम् इति परमतचकितैः वैशेषिकादिभिः परमतैः चकिताः भवन्ति मीमांसकाः अतः तैः शब्दनित्यत्वम् अङ्गीकृतं वस्तुतः शब्दनित्यत्वं नैव अङ्गीकार्यम् अतः सृष्टिप्रकरणे आकाशस्यापि सृष्टिः आम्नाता इति कृत्वा शब्दनित्यत्वं नाङ्गीकृतम् अस्माभिः परन्तु वेदोपि एवमेव खलु वेदस्यापि अनित्यत्वमेव कीदृशं नित्यत्वं क्रमस्यैव नित्यत्वम् अङ्गीक्रियते अस्माभिः क्रमस्य वेदस्य आनुपूर्वी क्रमः अस्ति खलु
तस्मान् नित्यैकरूपक्रमनियतिवशात् नित्यभावश्रुतीनाम् इति तत्त्वं ताकलापे। अतः नित्यैकरूपक्रमनियतिवशात् इति अनुगृहीतं तत्त्वं ताकलापे आचार्यैः। अतः एवं भवति इति। सरि, धन्यवादाः। आचार्य, इदानीं वेदस्य शब्दस्य अनित्यत्वं स्वीक्रियते चेत् वैकुण्ठलोके अपराकृतलोके अपि वेदघोषः सर्वदा श्रूयते इति श्रूयते। तर्हि तत्रापि अनित्यं भवति वा? कथं निर्वाहः? एवम् अस्ति। तत्र अन्यो विषयः, अत्र अन्यो विषयः। अत्र एकः विषयः ज्ञातो वा? शास्त्रवश्यत्वं तावत् अस्माकमेव भवति। प्राकृतलोके ये सन्ति तेषामेव शास्त्रवश्यत्वम्। नित्यसूरिणां वा मुक्तानां वा शास्त्रवश्यत्वं नास्ति। अत्र शास्त्रवश्यत्वं किमर्थम् इति चेत् तत्तत् पुण्यपापकर्मानुगुणम् उपाय अनुष्ठानार्थम्। अत एव त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन इत्येवं रीत्या भगवता उपदिश्यते। अतः अस्माभिः यानि कर्माणि कृतानि तदनुगुणम् अस्माकं शास्त्रवश्यत्वं सिद्ध्यति। नाम एकसोपानम् उपरि गत्वा देवतानामपि भवति इति अस्माभिः अङ्गीक्रियते। मीमांसकैः एवं नैव अङ्गीकृतं, तावदेव। अतः शास्त्रवश्यत्वं तेषां नास्ति। अवगतः? धन्यवादः। श्वः पश्यामः। धन्यवादाः। श्वः पश्यामः। प्रणामाः, धन्यवादाः। धन्यवादः। अत्र विरम्यते।